प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये यशद्वक्ताक्ष पारिसज्जावरिषितं विघ्नं निघ्नं च ततं विश्वक्षीणं समाक्षये गोविंद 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 अज्य श्री भगवतो महापुरुषस्य आज्य ब्रह्मणा विजय प्राप्ते श्वेत वराह कल्पे वैवस्वत मन्मंतरे कलियुगे प्रथम पादे जम्बोद्वीपे भरतवर्षे भरतखंडे मेरो अश्विन्नमर्तमानि व्यवहारगे चांद्रमानेन प्रभवादि षष्ठी संवत्सराणां मध्ये श्री क्रोधी राम संवत्सरे दक्षिणायने वर्ष ऋतु श्रावण मासे कृष्ण शुक्लपक्षे षष्ठिम्यायां वासरः वासरस्तु स्थिरवासरस्तायां चित्रानक्षत्रयुक्तायां शुभ नक्षत्र शुभयोग शुभकरण एवं गुण विशेषण विशिष्टायां अश्याम शुभदितो श्री भगवताज्ञाया भगवत्कैङ्कर्यरूपं श्रीमन्नारायण प्रीत्यर्थं श्री भोगश्रीनिवासमेत श्रीपद्मावती दिव्यश्री चरणारविन्दयोः राजराष्ट्राभिवृद्ध्यर्थं लोकक्षेमाभिवृद्ध्यर्थं सर्वेषां महाजनानां क्षेमस्वेन वीरविजयारोग्य अष्ट ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्षचतुर्विलफलपुरुषार्थसिद्ध्यर्थं इष्टकाम्यार्थसिद्ध्यर्थं मनोवाञ्छदाफलपूर्णफलसिद्ध्यर्थं राजद्वारि सर्वकार्यानुकूलसिद्ध्यर्थं श्रीपद्मावती परिपूर्णकटाक्षसिद्ध्यर्थं श्रीपद्मावती दिव्यश्रीचरणारविन्दयोः प्रातःकाल कल्याणोत्सवाङ्ग आचार्य मुखेन कारयिष्ये
मानसवर्जनः पुरुषमात्रेण ओम यावती वै पृथिवी तस्यै यमः आधिपत्यमित्याधिपत्यम् परीति इयायायः वै यमम् देवयजनमिति देवायजनम् अस्याः अनिर्याच्येत्यनिः याच्य अग्निम् चिनुते यमाय एनम् सः चिनुते ए अपेति इत इति अध्यवसाययतीत्यधि अवसाययति यमम् एव देवयजनमिति देवायजनम् अस्यै निर्याच्येतिनिः याच्य आत्मने ए अग्निम् चिनुते ए इष्वग्रेणेतीशो अग्रेण वै अस्याः अनामृतमित्यना आमृतम् इच्छन्तः न अविन्दन् ते देवाः एतत् यजुः अपश्यन् अपेति इत इति यत् एतेन अध्यवसाययतीत्यधि अवसाययति अनामृत इत्यना आमृते ए एव अग्निम् चिनुते ए उदिति हन्ति यत् एव अस्याः अमेध्यम् तत् अपेति हन्ति अपः अवेति वक्षति शान्त्यै ईशिकताः नीति वपति एतत् वै अग्नेः वैश्वानरस्य रूपम् रूपेण एव वैश्वानरम् अवेति रुन्धे ए ऊषान् नीति वपति पुष्टिः वै एषा प्रजननमिति प्राजननम् यत् ऊषा आह पुष्ट्या अम् एव प्रजनन इति प्राजनने अग्निम् चिनुते ए अथो इति सम् ज्ञान इति सम् ज्ञाने एव सम् ज्ञानमिति सम् ज्ञानम् हि एतत् पशूनाम् यत् ऊषा आह द्यावा पृथिवी इति द्यावा अपृथिवी सः आस्ता ते इति वियति इति वियति अब्रूता अम् अस्तु एव नौ सः यज्ञियम् इति यत् अमुष्या आह यज्ञियम् आसीत् तत् अस्याम् अदधात् ते उषा आह अभवन् यत् अस्याः यज्ञियम् आसीत् तत् अमुष्या अम् अदधात् तत् अधः चन्द्रमसि कृष्णम् उषान् निवपन्निति निवपन् अधः ध्यायेत् द्यावा पृथिव्योरिति द्यावा अपृथिव्योः एव यज्ञिये ए अग्निम् चिनुते ए अयम् सः अग्निः इति विश्वामित्रस्येति विश्वामित्रस्य सूक्तमिति सूक्तम् भवति एतेन वै विश्वामित्र इति विश्वामित्रः अग्नेः प्रियम् धाम अवेति अरुन्ध अग्नेः एव एतेन प्रियम् धाम अवेति रुन्धे छन्दोभिरिति छन्दोहाभिः वै देवाः स्वर्गमिति सुवहागम् लोकम् आयन् चतस्रः प्राचीः उपेति दधाति चत्वारि छन्दांसि छन्दोभिरिति छन्दोहाभिः एव तत् यजमानः स्वर्गमिति सुवहागम् लोकम् एति तेषाम् स्वर्गमिति सुवहागम् लोकम् यताम् दिशः समिति अव्लीयन्त ते द्वे इति पुरस्तात् समीची इति उपेति अदधत द्वे इति पश्चात् समीची इति ताभिः वै ते दिशः अदृगम्हन् यते द्वे इति पुरस्तात् समीची इति उपदधातीत्युपदधाति द्वे इति पश्चात् समीची इति दिशाम् विधृत्य इति विधृत्यै अथो इति पशवः वै छन्दागुंसि पशून् एव अस्मै समीचः दधाति अष्टौ उपेति दधाति अष्टाक्षरेत्यष्टा अक्षरा गायत्री गायत्रः अग्निः यावान् एव अग्निः तम् चिनुते अष्टौ उपेति दधाति अष्टाक्षरेत्यष्टा अक्षरा गायत्री गायत्री स्वर्गमिति सुवहागम् लोकम् अञ्जसा वेद स्वर्गस्येति सुवहागस्य लोकस्य प्रज्ञा अत्या इति प्राज्ञात्यै त्रयोदशेति त्रयः दश लोकम् प्रणा इति लोकम् प्रणाः उपेति दधाति
एक विंशतिरित्येक विंशतिः समिति पद्यन्ते प्रतिष्ठेति प्रतिस्था वै एक विंश इत्येक विंशः प्रतिष्ठेति प्रतिस्था गार्हपत्य इति गार्हपत्यः एक विंशस्येत्येक विंशस्य एव प्रतिष्ठामिति प्रतिस्था गार्हपत्यमिति गार्हपत्यम् अनु प्रतीति तिष्ठति प्रतीति अग्निम् चिक्यानः तिष्ठति यः एवम् वेद पञ्चचितीकमिति पञ्चचितीकम् चिन्वीता प्रथमम् चिन्वानः पान्तः यज्ञः पान्ताः पशवः यज्ञम् एव पशून् अवेति रुन्धे त्रिचितीकमिति त्रिचितीकम् चिन्वीता द्वितीयम् चिन्वानः त्रयः इमे लोकाः एषु एव लोकेषु प्रतीति तिष्ठति एकचितीकमित्येकचितीकम् चिन्वीता तृतीयम् चिन्वानः एकधेत्येकाधा वै सुवर्ग इति सुवहागः लोकः एकवृतेत्येकावृत अ एव सुवर्गमिति सुवहागम् लोकम् एति पुरीषेण अभीति ऊहति तस्मात् मागुंसेन अस्थिच्छन्नम् न दुश्चर्मेति दुःचर्म भवति यः एवम् वेद पञ्चचितयः भवन्ति पञ्चभिरिति पञ्चभिः पुरीषैः अभीति ऊहति दशा समिति पद्यन्ते दशा अक्षरेति दशा अक्षरा अविराडिति विराट् अन्नम् विराडिति विराट् विराजीति विराजी एव अन्नाद्य इत्यन्न अद्य ए प्रतीति तिष्ठति वीति वै एतौ द्विषाते इति यः च पुरा अग्निः यः च उखायाम् समिति इतम् इति चतस्रभिरिति चतस्रभिः संनीति वपति चत्वारि छन्दागुंसि छन्दागुंसि खलु वै अग्नेः प्रिया तनोः प्रियया एव एनौ तनुवा असमिति शास्ति समिति इतम् इति आह तस्मात् ब्रह्मणा क्षत्रम् समिति एति यत् संयुप्येति संयुप्य विहरतीति विहरति तस्मात् ब्रह्मणा क्षत्रम् वीति एति ऋतुभिरित्यऋतुभिः वै एतम् दीक्षयन्ति सः ऋतुभिरित्यऋतुभिः एव विमुच्य इति विमुच्यः माता इव पुत्रम् पृथिवी पुरीष्यम् इति आह ऋतुभिरित्यऋतुभिः एव एनम् दीक्षयित्वा ऋतुभिरित्यऋतुभिः वीति मुञ्चति वैश्वानर्या शिक्यम् एति दत्ते स्वदयति एव एनत् नैरृतिरिति नैः ऋतीः कृष्णाः तिस्रः तुषपक्वा इति तुषपक्वाः भवन्ति निरृत्या इति निःरृत्यै वै एतत् भागधेयमिति भागाधेयम् यत् तुषाः निरृत्या इति निःरृत्यै रूपम् कृष्णम् रूपेण एव निरृतिमिति निःरृतिम् निरवदयत इति निः अवदयते इमाम् दिशम् यन्ति एषा वै निरृत्या इति निःरृत्यै दिक् स्वायाम् एव दिशि निरृतिमिति निःरृतिम् निरवदयत इति निः अवदयते सकृत इति स्वकृते इरिणे उपेति दधाति प्रदर इति प्रदरे वा एतत् वै निरृत्या इति निःरृत्याः आयतनमित्या आयतनम् स्वे एव आयतन इत्या आयतने निरृतिमिति निःरृतिम् निरवदयत इति निः अवदयते शिक्यम् अभि उपेति दधाति नैरृत इति नैः ऋतः वै पाशा साक्षादिति सा अक्षात् एव एनम् निरृति पाशादिति निरृति पाशात् मुञ्चति तिस्रः उपेति दधाति त्रयधा विहित इति त्रयधा विहितः वै पुरुषः यावान् एव पुरुषः तस्मात् निरृतिमिति निःरृतिम् अवेति यजते एपराचीः उपेति दधाति पराचीम् एव अस्मात् निरृतिमिति निःरृतिम् प्रेति नुदते अप्रतीक्षमित्यप्रति ईक्षम् एति यन्ति निरृत्या इति निःरृत्याः अन्तर्हित्या इत्यन्तः हित्यै मार्जयित्वा उपेति तिष्ठन्ते
मेध्यत्वायेति मेध्यात्वायागार्हपत्यमिति गार्हपत्यम् उपेति तिष्ठन्ते निरृति लोक इति निरृति लोके एवाचरित्वा भूताः देवलोकमिति देवालोकम् उपावर्तन्त इत्युपा आवर्तन्ते एकया उपेति तिष्ठन्ते एकधेत्येकाधा एवायजमाने वीर्यम् दधति निवेशन इति निवेशनः संगमन इति संगमनः वसूना इति आह प्रजयति प्राजा वै पशवः वसु प्रजयति प्राजया एव एनम् पशुभिरिति पशुभिः समिति अर्धयन्ति पुरुषमात्रेणेति पुरुषमात्रेण वीति मिमीते यज्ञेन वै पुरुषः सम्मित इति सम्मितः यपरुषेति यज्ञापरुष एव एनम् वीति मिमीते यावान् पुरुषः ऊर्ध्वबाहुरित्यूर्ध्वा बाहुः तावान् भवति एतावत् वै पुरुषे वीर्यम् वीर्येण एव एनम् वीति मिमीते पक्षी भवति न हि अपक्षः पतितुम् अर्हति अग्निना अपक्षौ द्राघीयागुंसौ भवतः तस्मात् पक्षप्रभयागुंसीति पक्षाप्रभयागुंसि वयागुंसि व्याममात्राविति व्याममात्रौ पक्षौ च पुच्छम् च भवति एतावत् वै पुरुषे वीर्यम् वीर्यसम्मित इति वीर्यसम्मितः वेणुना वीति मिमीते आग्नेयः वै वेणुः सयोनित्वायेति सयोनित्वाय यजुषा युनक्ति यजुषा कृषति व्यावृत्या इति वि आवृत्यै षड्गवेनेति षट् गवेन कृषति षट् वै ऋतवः ऋतुभिरित्युतुभिः एव एनम् कृषति यत् द्वादशगवेनेति द्वादशगवेन संवत्सरेणेति संवत्सरेण एव इयम् वै अग्नेः अतिदाहात्यतिदाहात् अबिभेत् सा एतत् द्विगुणमिति द्विगुणम् अपश्यत् कृष्टम् च अकृष्टम् च ततः वै इमाम् न अतीति अदहत् यत् कृष्टम् च अकृष्टम् च भवति अस्याः अनतिदाहायेत्यनतिदाहाय द्विगुणमिति द्विगुणम् तु वै अग्निम् उद्यन्तुमित्युत यन्तुम् अर्हति इति आहुः यत् कृष्टम् च अकृष्टम् च भवति अग्नेः उद्यत्या इत्युत यत्यै एतावन्तः वै पशवः द्विपाद इति द्विपादः च चतुष्पाद इति चतुः पादः च तान् यत् प्राचः उत्सृजेदित्युत सृजेत् रुद्राय अपीति दध्यात् यत् दक्षिणा पितृभ्य इति पितृभ्यः नीति धुवेत् यत् प्रतीचः रक्षागुंसि हन्युः उदीचः उदिति सृजति एषा वै देवमनुष्याणामिति देवमनुष्याणाम् शान्तादिक् ताम् एव एनान् अनु उदिति सृजति अथो इति खलु इमाम् दिशम् उदिति सृजति असौ वै आदित्यः प्राण इति प्राणः प्राणमिति प्राणम् एव एनान् अनु उदिति सृजति दक्षिणा पर्यावर्तन्त इति परि आवर्तन्त एव वीर्यम् अन्विति पर्यावर्तन्त इति परि आवर्तन्ते तस्मात् दक्षिणः अर्धः आत्मनः वीर्यावत्तर इति वीर्यावत्तरः अथो इति आदित्यस्य एव आवृतमित्या आवृतम् अन्विति पर्यावर्तन्त इति परि आवर्तन्ते तस्मात् परा अञ्चः पशवः वीति तिष्ठन्ते ए प्रत्यञ्चः एति वर्तन्ते ए तिस्रस्तिस्र इति तिस्रः तिस्रः सीताः कृषति त्रिवृतमिति त्रिवृतम् एव यज्ञमुख इति यज्ञामुखे वीति यातयति ओषधीः वपति ब्रह्मणा अन्नम् अवेति रुन्धे अर्के अर्कः चीयते चतुर्दशभिरिति चतुर्दशभिः वपति सप्त ग्राम्याः ओषधयः सप्त आरण्याः उभयीषाम् अवरुध्या इत्यवरुध्यै अन्नस्यान्नस्येत्यन्नस्य अन्नस्य वपति अन्नस्यान्नस्येत्यन्नस्य अन्नस्य
अवरुध्य इत्यवरुध्य कृष्टे वपति कृष्टे हि ओषधयः प्रतितिष्ठन्तीति प्रतितिष्ठन्ति अनुसीतमित्यनुसीतं वपति प्रजात्या इति प्रजात्यै द्वादशस्विति द्वादशासु सीतासु वपति द्वादशमासाः संवत्सर इति संवत्सरः संवत्सरेणेति संवत्सरेण एव अस्मै अन्नम् पचति यत् अग्निचिदित्यग्निचित् अनवरुद्धस्येत्यनवरुद्धस्य अश्नीयात् अवरुद्धेनेत्यवरुद्धेन वीति रुध्येत ये वनस्पतीनां फलग्रहय इति फलग्रहयः तान् इद्भे अपि प्रेति उक्षेत् अनवरुद्धस्येत्यनवरुद्धस्य अवरुद्ध्य इत्यवरुद्ध्यै दिग्भ्यः दिग्भ्य इति दिग्भ्यः लोष्टान् समिति अस्यति दिशाम् एव वीर्यम् अवरुद्ध्येत्यवरुद्ध्य दिशाम् वीर्ये अग्निम् चिनुते यम् द्विष्यात् यत्र सः स्यात् तस्यै ईदिशः लोष्टम् एति हरेत् इषम् ऊर्जम् अहम् इतः एति ददे इति इषम् एव ऊर्जम् तस्यै ईदिशः अवेति रुन्धे एक्षोधुकः भवति यः तस्याम् दिशि भवति उत्तरवेदिमित्युत्तरवेदिम् उपेति वपति उत्तरवेद्यामित्युत्तरवेद्या हि अग्निः चीयते अथो इति पशवः वै उत्तरवेदिरित्युत्तरवेदिः पशून् एव अवेति रुन्धे अथो इति यज्ञपरुष इति यज्ञपरुषः अनन्तरित्या इत्यनन्तः इत्यै अग्ने एतव श्रवः वयः इति सिकताः नीति वपति एतत् वै अग्नेः वैश्वानरस्य सूक्तमिति सूक्तम् सूक्तेनेति सूक्तेन एव वैश्वानरम् अवेति रुन्धे षट्भिरिति षट्भिः नीति वपति षट् वै ऋतवः संवत्सर इति संवत्सरः संवत्सर इति संवत्सरः अग्निः वैश्वानरः साक्षादिति साक्षात् एव वैश्वानरम् अवेति रुन्धे समुद्रम् वै नाम एतत् छन्दः समुद्रम् अन्विति प्रजा इति प्राजाः प्रेति जायन्ते यत् एतेन सिकताः निवपतीति निवपति प्रजानामिति प्राजाना प्रजननायेति प्रजननाय इन्द्रः वृत्राय वज्रम् प्रेति अहरत् सः त्रेधा वीति अभवत् स्भ्यः तृतीयम् रथः तृतीयम् यूपः तृतीयम् ये अन्तःशरा इत्यन्तः शराः अशीर्यन्ता ताः शर्कराः अभवन् तत् शर्कराणाम् शर्करत्वमिति शर्करात्वम् वज्रः वै शर्कराः पशुः अग्निः यत् शर्कराभिः अग्निम् परिमिनोतीति परिमिनोति वज्रेण एव अस्मै पशून् परीति गृह्णाति तस्मात् वज्रेण पशवः परिगृहीता इति परिगृहीताः तस्मात् स्थेयान् अस्थेयसः न उपेति हरते त्रिसप्ताभिरिति त्रिसप्ताभिः पशुकामस्येति पशुकामस्य परीति मिनुयात् सप्ता वै शीर्षण्या आह प्राणा इति प्राणाः प्राणा इति प्राणाः पशवः प्राणैरिति प्राणैः एव अस्मै पशून् अवेति रुन्धे तृणवाभिरिति त्रिणवाभिः भ्रातृव्यपत इति भ्रातृव्यापतः त्रिवृतमिति त्रिवृतम् एव वज्रम् संभृत्येति संभृत्य भ्रातृव्याय प्रेति हरति स्तृत्यै अपरिमिताभिरित्यपरिमिताभिः परीति मिनुयात् अपरिमितस्येत्यपरिमितस्य अवरुध्य इत्यवरुध्यै यम् कामयेत अपशुः स्यात् इति अपरिमित्येत्यपरिमित्या तस्य शर्कराः सिकताः वीति ऊहेत् अपरिगृहीत इत्यपरिगृहीते एव अस्य विशोचीनम् रेतः परेति सिञ्चति अपशुः एव भवति यम् कामयेत पशुमानिति पशुमान् स्यात् इति परिमित्येति परिमित्या तस्या शर्कराः
सिकताः वीति उहेत परिगृहीत इति परिगृहीत एव अस्मै समीचीनम् रेतः सिञ्चति पशुमानिति पशुमान् एव भवति सौम्या वीति उहति सोमः वै रेतोधा इति रेतः धाः रेतः एव तत् दधाति गायत्र्या ब्राह्मणस्य गायत्रः हि ब्राह्मणः त्रिष्टुभा राजन्यस्य त्रैष्टुभः हि राजन्यः संयुमिति संयुम् बार्हस्पत्यम् मेधः न उपेति अनमत् सः अग्निम् प्रेति अविशत् सः अग्नेः कृष्णः रूपम् कृत्वा उदिति आयत सः अश्वम् प्रेति अविशत् सः अश्वस्य अवान्तरशफ इत्यवान्तरशफः अभवत् यत् अश्वम् आक्रमयतीत्याक्रमयति यः एव मेधः अश्वम् प्रेति अविशत् तम् एव अवेति रुन्धे प्रजापतिनेति प्रजापतिना अग्निः चेतव्यः इति आहुः प्राजापत्य इति प्राजापत्यः अश्वः यत् अश्वम् आक्रमयतीत्याक्रमयति प्रजापतिनेति प्रजापतिना एव अग्निम् चिनुते पुष्करपर्णमिति पुष्करपर्णम् उपेति दधाति योनिः वै अग्नेः पुष्करपर्णमिति पुष्करपर्णम् स योनिमिति स योनिम् एव अग्निम् चिनुते अपाम् पृष्ठम् असि इति उपेति दधाति अपाम् वै एतत् पृष्ठम् यत् पुष्करपर्णमिति पुष्करपर्णम् रूपेण एव एनत् उपेति दधाति ब्रह्मजज्ञानम् इति रुक्मम् उपेति दधाति ब्रह्ममुख इति ब्रह्ममुखः वै प्रजापतिरिति प्रजापतिः प्रजा इति प्राजाः असृजत ब्रह्ममुख इति ब्रह्ममुखः एव तत् प्रजा इति प्राजाः यजमानः सृजते ब्रह्मजज्ञानम् इति आह तस्मात् ब्राह्मणः मुख्यः मुख्यः भवति यः एवम् वेद ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति न पृथिव्याम् न अन्तरिक्षे न दिवि अग्निः चेतव्यः इति यत् पृथिव्याम् चिन्वीत पृथिवीम् शुचा अर्पयेत् न ओषधयः न वनस्पतयः प्रेति जायेरन् यत् अन्तरिक्षे चिन्वीत अन्तरिक्षम् शुचा अर्पयेत् न वयागुंसि प्रेति जायेरन् यत् दिवि चिन्वीता दिवम् शुचा अर्पयेत् न पर्जन्यः वर्षेत् रुक्मम् उपेति दधाति अमृतम् वै हिरण्यम् अमृते एव अग्निम् चिनुते प्रजात्या इति प्रजात्यै हिरण्मयम् पुरुषम् उपेति दधाति यजमानलोकस्येति यजमानलोकस्य विधृत्या इति विधृत्यै यत् इष्टकायाः आतृन्नमित्यातृन्नम् अनुपदध्यादित्यनु उपदध्यात् पशूनाम् च यजमानस्य च प्राणमिति प्राणम् अपीति दध्यात् दक्षिणतः प्राञ्चम् उपेति दधाति दाधार यजमानलोकमिति यजमानलोकम् न पशूनाम् च यजमानस्य च प्राणमिति प्राणम् अपीति दधाति अथो इति खलु इष्टकायाः आतृन्नमित्यातृन्नम् अनु उपेति दधाति प्राणानामिति प्राणानाम् उत्सृष्ट्या इत्युत् उत्सृष्ट्या इत्युत् सृष्ट्यै द्रप्सः च स्कन्दा इति अभीति मृशति होत्रासु एव एनम् प्रतीति स्थापयति सृचौ उपेति दधाति आज्यस्य पूर्णाम् कार्ष्मर्यमयीमिति कार्ष्मर्यामयीम् दद्धः पूर्णाम् औदुम्बरीम् इयम् वै कार्ष्मर्यमयीति कार्ष्मर्यामयी असौ औदुम्बरी इमे इति एव उपेति धत्ते तूष्णीम् उपेति दधाति न हि इमे इति यजुषा आप्तुम् अर्हति दक्षिणाम् कार्ष्मर्यमयीमिति कार्ष्मर्यामयी उत्तरामित्युत्तराम् औदुम्बरीम् तस्मात् अस्याः असौ उत्तरेत्युत्तरा आज्यस्य पूर्णाम् कार्ष्मर्यमयीमिति कार्ष्मर्यामयीम्
वज्रः वै आज्यम् वज्रः कार्ष्मर्यः वज्रेण एव यज्ञस्य दक्षिणतः रक्षागुंसि अपेति हन्ति दद्धः पूर्णाम् औदुम्बरीम् पशवः वै दधि ऊर् उदुम्बरः पशुषु एव ऊर्जम् दधाति पूर्णे इति उपेति दधाति पूर्णे इति एव एनम् अमुष्मिन् लोके उपेति तिष्ठेते इति विराजीति वीराजे अग्निः चेतव्यः इति आहुः सृक् वै विराडिति वीराट् यत् सृचौ उपदधातीत्युपादधाति विराजीति वीराजे एव अग्निम् चिनुते यज्ञमुखे यज्ञमुख इति यज्ञमुखे यज्ञमुखे एवै क्रियमाणे यज्ञम् रक्षागुंसि जिघागुंसन्ति यज्ञमुखमिति यज्ञामुखम् रुक्मः यत् रुक्मम् व्याघारयतीति वि आघारयति यज्ञमुखादिति यज्ञामुखात् एव रक्षागुंसि अपेति हन्ति पञ्चभिरिति पञ्चाभिः व्याघारयतीति वि आघारयति पाङ्क्तः यज्ञः यावान् एव यज्ञः तस्मात् रक्षागुंसि अपेति हन्ति अक्ष्णया व्याघारयतीति वि आघारयति तस्मात् अक्ष्णया पशवः अङ्गानि प्रेति हरन्ति प्रतिष्ठित्या इति प्रतिस्थित्यै ॐ सन्ना देवीर्भिस्राय आपो भवन्तु पीतये सिञ्जोर्भिस्रावन्तु नः ॐ स्तवा नमग्न आवाहयातु धानम् किमीदिनम् तुम् हि देव वन्दितो हन्ता तस्योऽर्भभूवीथा आद्यस्य परमे स्थिञ्जाता वेदस्तनो वसन् अग्ने तोलस्य प्रासानयातु धान्धान् विलापया विलापन्तु यातु धाना अत्रिणो ये के मेदिनाः अथेदमग्नेनो हविरिन्द्रश्च प्रतिहर्यतम् अग्निः पूर्व आराभताम् प्रेन्द्रो नदत बाहुमान् ब्रवीत सर्वो यातु मानयमस्मीत्येत्य पश्यामदे वीर्यम् जातवेदप्रणो ब्रूहि यातु धानान्द्रजक्षः त्वया सर्वे परितप्ता पुरस्तात्त आयन्त प्रब्रुवाणावुपेदम् आरावस्तु जातवेदोऽस्माकार्थाय जज्ञिरे दूतो नो अग्ने भूत्वा या दधानान् विलापय तमग्ने या दधानानुपाबद्धा यः वाह अधेष्ठामिन्द्रो वज्रेणापि शेरषाणि वृश्चत् इदं हविर्या दधानान्नदीभिर्णामिव वाहत् य इदं स्त्रीपुमानकारिहसस्तुवताञ्जनाः अयं स्तुवान आगामदिमं स्म प्रतिहर्यतां बृहस्पतेवसे लब्ध्वाग्नेरो मा विविध्यतम् यातुधानस्य सोमपजिः प्रजां नयस्त्वच निस्तुवानस्यापाता या परमक्षितावारम् यत्र एषामग्ने जने मानवेत्थगुहा सतामत्रिणां जातवेदः तां स्तं ब्रह्माणा वावृधानो जक्षेषां तदतरहामग्ने अस्मिन् वसुवसावोधारयन्तिन्द्रपूटावरुणो मित्रो अग्निः इममादित्यावत विश्वे च देवा उत्तारस्मिन् ज्योतिर्धारयन्तु अस्य देवा प्रसज्योतिरस्तु सूर्यो अग्निरुतबाहिरण्यम् सपत्ना अस्मदधारे भवन्तु तमन्नाकमधीरोह एवम् एनेन्द्राय समभारपयांसित्तमेन ब्रह्माणा जातवेदः तेन त्वमग्न इह वर्धय एवं सा जातानां श्रेष्ठ्य आधेत्येनम् ऐराम् यज्ञमुदवर्चोद् देहण्डाय स्फोटामुदचित्तान्यज्ञे सपत्ना अस्मदधारे भवन्तु तमन्नाकमधीरोह एवम् अयम् देवा नामसो रोविराजदिवसा हि सत्यावरुणस्य राज्ञाः तदस्परि ब्रह्माणा जादादान उग्रस्य मञ्जोरिधिमन्नायामि नमस्ते राजन्वरुणास्तु मञ्जवे विश्वम् चिक्रणि जगेति दृग्धम् सहस्रामण्ड्यान्तु वामि साकम् सुतञ्जीवाति शरदस्तभाजम् यतो वक्थान्रोतम् जिह्वया वृजनम् बहु राज्ञस्ता सत्यधर्मणो मुञ्जामि वरुणादहम् मुञ्जामि त्वा वैश्वानराधर्णवान्माहतस्परि सजातानुग्रेहावादब्रह्मजापा चिकीहिनः वषट्ते पोषण्यस्मिन् सूता आवर्यमाहोता आकृणोत् वेदाः जाताम् नार्युतप्राजाता विपर्वाणि जहताम् सूतवा ऊम् चतस्रादिवप्रयशश्चतस्रो भूम्या उत देवागर्भम् समैरजन्तम् योर्नवन्तु सूतावे
सोषाव्योन्नोत विजोनमसी श्रद्धया आशोषणे तमवत्तम विष्करे सृजाम नेवा मांसेन पीवास नेवा मज्जस्वाहातम अवेत पृष्ठ सेवा लंसने ए जरायवत्तवेवा जराजोपज्यताम पिते ए भिरद्विमेहा नम विजो नम विगवीनी के विमातरंज पुत्रंज विको मारंज राजुना वा जराजोपज्यताम यथा वातो यथा मनो यथा पतम इति पक्षिणाः एवात्मदासमास साकंजरायु नापता वा जरायुपज्यताम जरायुज प्रथम श्रीजावृषापात प्रजा स्तनयन्नेदवृष्ट्या सनो अमृडाति तन्वारुजगो हृजंजये कमोजस्त्रेधा वीजक्रमे अंगे ए अंगे ज्योतिषा आसश्रियानं नामस्यन्तस्त्वा हविषा आविधेम अंगान्जामंगान् हविषा आविधेमयो अग्राभीत् पर्वा अस्याग्रभीताम् मुंचसे एर शक्त्यावत कासजे ए नंबरिष्परा विवेशा जो अस्या यो अभ्रजावा आधजायस्त जुष्णो वनस्पदे इंतजताम पर्वातामस्च सम्मे परस्मे गात्रा आय समस्तवा राजमे सम्मे ए जदर्भ्यो अंगे ए भ्यस्यमस्तु तन्वे हे मम नमस्ते अस्तु विद्युते नमस्ते स्तन इत्नवे नमस्ते अस्तुस्माने येना आधूडासे अस्यासि नमस्ते प्रवतो न पाजतस्तपस्तमोहासि मृडया आनस्तनो भ्योमयस्तोकेभ्यस्कृधि प्रवादो न पान्नम एवास्तुतुभ्यन्नमस्ते हेतयेतभूषे जगृण्मः विद्मते धामा परमङ्गुहायत्सामुद्रेऽन्तर्निहिताजनाभिः यान्त्वा देवासृजन्त विस्तैषम् गृण्भाना असानाय धृष्टम् सानो अमृड विदधे एकृणानादस्यै ते नमो अस्तु देवी भगामस्यावर्च आदिश्यधे वृक्षादेवस्रजम् महाबुद्धि पर्वातोज्जृष्वा आस्ताम् एताते ए राजन् कन्या आवधूनधूयतां जमां सा मातर्बध्यतां गृहे धो भ्रातरधो पितुः एताते ए कुलपारा आजन्तामूते परे दद्मसि ज्वाक्पदृष्वा आसाता आसेरष्टस्तमोऽप्याते असीतस्य ते ब्रह्माणा कश्यपश्च गयश्च च अन्धकोशमेव जामयोऽपि नश्चामि ते भगम् सं श्रावन्तु सिन्धावस्संवातास्तम्पादत्रिणाः इमं यज्ञं प्रतिमो मेजुषन्तां संश्राव्येन हविषा आजुहोमि इहैव हवमाया आतम इह संश्रावण उतेमं वर्धयता गिरः इहैतसर्वोऽयप्पसरस्मिन् तिष्ठतया रजिः येन दीनां संस्रवन्त्युत्सा आसस्तदमक्षीताः तेभिर्मेतर्वै संश्रावैर्धनं संश्रावयामसि ये एमाभास्याहं रात्रिमृतस्थिर्राजमत्रिणाहम् अग्निस्त्रियो यातः अस्मभ्य मधिब्रवत् सीताजाध्याहवरोणसीताजाग्निरुपावति सीतं महेन्द्रप्रायच्छत्तदङ्गजाधजातानम् इदं विष्कन्धं दहत इदं बाधते ये एमा भास्याहं रात्रिमृतस्थिर्राजमत्रिणाः अग्निस्त्रियो यातः अस्मभ्यमधिब्रवत् सीताजाध्याहवरोणसीताजाग्निरुपावति सीतं महेन्द्रप्रायच्छत्तदङ्गजाधजातानम् इदं विष्कन्धं दहत इदं बाधते अत्रिणाः ॐ यां कल्पयन्ति वहतो वधूमेव विस्तरूपां हस्ताकृतां चिकित्सवाहं साराधेत्वपानदाम एनां शिरषण्पती नस्वती कर्णिनी कृत्याकृता सम्भूता विस्तरूपं साराधेत्वपानदाम एनां शूद्रकृता राजाकृता स्त्रीकृता ब्रह्मविकृतां जाजापत्या आनत्येव कर्तारं बन्धुरिच्छत् अनयाहमोरध्या सर्वा अकृत्या आदोदशम् यां क्षेत्रे चक्रुर्याङ्गोषयां वा आते पुरुषेषु अघमस्त्वघकृते सपदश्चपधीयते प्रत्युक्प्रातिप्रहन्नो यथा अकृत्याकृतं हनात् प्रतीचीना आङ्गिरसोऽध्यक्षो न पुरोहितः प्रतीचि कृत्या आकृत्यामुन्कृत्याकृतो ओजहि यस्तोवाच परेहीति प्रतिकूलामधायम् तङ्कृत्येऽभिनिवर्तस्तमास्मानिच्छो अनागसाः यस्ते परोंशदन्दधोरथस्य वर्भुर्धिया तङ्गच्छत्र तेया नमज्ञा आदस्तेयञ्जनाः ए त्वा आकृत्वाले एभिरे विद्धला अभिचारिणाः संवेदं कृत्वा दोषानं प्रति भर्तपूर्णस्तरं
तेन त्वा स्नपयामसि यद्दुर्भगां प्रश्नापितां मृतवत्सामपे यमाम् अपेदमत्सर्वम् अपेदसर्वं मत्पापं द्रवीणमोपातिष्ठत् यत्ते पितृभ्यो ददातो यज्ञेवानामाजगृहुः सन्देश्यात्सर्वस्मात् पापादिमाञ्चन्तत्वराधीः देवेन सात्पुत्र्यान्नामग्राहात् सन्देश्यादभिनिष्कृतात् मुञ्चन्तत्वा विरुधो अवीर्येण मुञ्चन्तत्वा विरुधो अवीर्येण ब्रह्माण लग्भिपया सरषीणाम् यथा वातश्चावयात् भूम्या आरेणमन्तरिक्षाच्छाभ्रम् एवामत्सर्वं दुर्भूतं ब्रह्माणत्तमपायति अपक्रामनानादेवन दागद्धभीवां कर्तॄन्नक्षत्वेतोर्ता ब्रह्माणा वीर्यावत अयं पन्था कृत्यैतत्वा नयामोऽभिप्रहीतां मृदित्वा प्रहिण्मः तेनाभियाहि भञ्जरस्वदेव वाहिनी विस्तरोपागुरोटिनी पराक्ते ज्योतिरपादन्ते अर्पाखण्डत्रास्पदया न कृणुष्व परे एणेह नवतिर्नाव्याः अति दुर्गा श्रोत्या माक्षानिष्ठा परे एहि वातायव वृक्षाण्यम्रोणेः पादयमागामस्तम्भ्रोषमुच्छेदैनां कर्तॄन्निवृत्येत कृत्ये प्रजास्त्वाजा बोधया यान्ते बर्हिर्यां स्मशाने क्षेत्रे कृत्यां वा लघं वा निजघ्नुः अग्नौ वा आत्वागारः प्रत्यभिचेरुपाकं सन्तं धीरातर अनागसम् उपाहृतमनोबुद्धिखा तम्बैरं सार्जन् वा विदामकर्त्रम् तदेत आभूतं तत्रास्त्वा इव विवर्तताम् हन्तो कृत्यागृतप्रजायम् स्वायसा असयत्सन्तनो गृहे विद्मादे कृत्ये दधा परंशीम् उत्तिष्ठेव परे हितोज्ञाते किमहेच्छाति ग्रीवास्ते कृत्ये पादोजापि कृष्यामि निर्द्रावम् इन्द्राग्नेयस्मान्नक्षतां जो प्रजानां प्रजापादीम् सोमो राजाधिपां नुडिता च भूतस्या नपता यो मणयन्तु भवा सर्वावस्थतां पापकृते कृत्यागृते दुष्कृते विद्युतं देवहेतिं यज्जेधद्विपदे चतुष्पदे कृत्यागृता सम्भृता विश्वरूपां सेतो होष्टापादि भूत्वा पनःपरे एह दक्षिणे अभ्याहाक्ताक्ता स्वारङ्कृता सर्वं भरं ते दुरितं परे एहि जानीहि कृत्ये तारं हृदेवापितरं स्वं परे एहि कृत्ये मानिष्ठो विद्धस्येव पदन्नाय मृगस्य मृगस्तन्नत्वानि कर्तुमर्हति उदहं दिवोर्भाजनं प्रत्यादाय पारयिष्वा उदपूर्वस्य नग्धतानि हञ्जपारप्रति एतद्धृणमेव चोधेहि यथा ये यथा यस्त्वा आचकारतं प्रति अनागो हत्या वै भीमा कृत्येमानोगावस्सम्पुरुषं वधीः यत्रा यत्रासनिः तदतस्थोत्था आपयामसि पर्णाल्लघीयसि भवाम् एतस्य तमसावृतजाले एनाभिहिता इव सर्वा आसंलप्येत कृत्या पुनः कर्त्रे प्रहिण्मति कृत्याकृतो अवलघिनोऽभिनिष्कारेण प्रजा मृणीः कृत्येमोच्छेषामोन्कृत्याकृतो ओजहि यथा सौर्यो अमुच्यते तमासस्फुरणात्रिंजः त्रिंशश्च केतून् एवाहं सर्वं दुर्भूतं ब्रह्माणोत्येवाहं सर्वं दुर्भूतं कर्त्रं कृत्याकृत अकृतम् अस्तीव रजो अधिरितं जाहामि संज्ञानं प्रज्ञानं जानत अभिजानते सङ्कल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लुप्तं क्लुप्तं श्रेयो वसीय आयत्सम्भूतं भूतं चित्रकेतुप्रभानाभान् सम्भान् ज्योतिष्माजस्तेजस्वातपज्ञस्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याण
स्वयं आतृणाम इति स्वयं आतृणाम उपेति दधाति यम वै स्वयमातृणेति स्वयं आतृणा इमाम एव उपेति धत्ते अश्वम उपेति घ्रापयति प्राणमिति प्राणम एव अस्याम दधाति अथो इति प्राजापत्य इति प्राजापत्यः वै अश्वः प्रजापतिनेति प्रजापतिना एव अग्निम चिनुते प्रथमा इष्टका उपधीयमानेत्युपधीयमाना पशूनां च यजमानस्य च प्राणमिति प्राणम उपेति दधाति स्वयमातृणेति स्वयं आतृणा भवति प्राणानामिति प्राणानाम् उत्सृष्ट्या इत्युत सृष्ट्यै अथो इति स्वर्गस्येति स्वभागस्य लोकस्य अनुख्यात्या इत्यनुख्यात्यै अग्नौ अग्निः चेतव्या इति आहुः एषः वै अग्निः वैश्वानरः यत् ब्राह्मणः तस्मै प्रथमाम् इष्टकाम् यजुष्कृतामिति यजुः कृताम् प्रेति यच्छेत् ताम् ब्राह्मणः च उपेति दध्याताम् अग्नौ एव तत् अग्निम् चिनुते ईश्वरः वै एषः आर्तिम् आर्तोरित्या अर्तोः यः अविद्वान् इष्टकाम् उपदधातीत्युपादधाति त्रीन् परान् दद्यात् त्रयः वै प्राण इति प्राणाः प्राणानामिति प्राणानाम् स्मृत्यै द्वौ एव देयौ द्वौ हि प्राणाविति प्राणौ एकः एव देयः एकः हि प्राण इति प्राणः पशुः पूर्णाहुतिमुक्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा
మదనము రాయలకు పెట్టని కోట పతి మదన సుఖ రాజ్య భారంబు నిలుప పతి మదన సుఖ రాజ్య భారంబు నిలుప Oh.